ॐ अध श्री आञ्जनेय नवरत्नमाला स्तोत्रम्। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पदे। यस्य त्वेतानि चत्वारि वानरेन्द्राय धातवा स्मृतिर्मतिर्धृतिर्दाक्ष्यं सकर्मसु न सीदति। अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्राय मानिलेभ्यो नमोऽस्तु चन्द्रार्का मरुद्गणेभ्यः। प्रिया न सम्भवे दुःखम् अप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनाम्। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यज्जस्ति पतिशुश्रूषा यज्जस्ति चरितं तपः यदि वाश्चैकपत्नीत्वं सीतो भव हनुमतः। निवृत्तवनवासं तं त्वया सार्धमर्युदमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम्। क्षिप्रं द्रक्ष्यसि राघवम् क्षिप्रं द्रक्ष्यसि राघवम्। इति श्री आञ्जनेय नवरत्नमाला स्तोत्रम् सम्पूर्णम्।